दुर्गेषु स्थानेषु शन्नोदे देवीरभिष्टाजे य इमं दुर्गास्तावं पुण्यं रात्रौ सदा पाठेत् रात्रिः कुशीकः सौभरो रात्रिर्वाभारद्वाजी रात्रिस्तवं गायत्रौ रात्री सूक्तं जापे नित्यं तत्कालामुपपद्याते न योनिं पुनराजाति सर्वपापैः प्रमुच्यते क्षीरेण स्नापीता दुर्गा चन्दनेन विलेपीता बिल्वापत्रकृता पीडा नमो दुर्गे नमो नमः सर्वभूतपीशाचेभ्यः सर्वसर्प सरीसृपैः दैवेभ्यो मानुषेभ्यश्च उभयेभ्योऽभिरक्षा माम् या ऋग्वेदे स्तुता देवी काश्यपे